नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः वादिप्रकरणस्य अद्य 39अधिकशततमे पाठे भवतां सर्वेषां श्रोतॄणां स्वागतमस्ति। विगते पाठे शिक्ष धातोः रूपाणि उक्तानि, किंच भिक्ष धातोः अर्थोऽपि वर्णितः। इदानीं भिक्ष धातोः रूपाणि निगद्यन्ते। लटि भिक्षते भिक्षेते भिक्षन्ते, भिक्षसे भिक्षेथे भिक्षध्वे, भिक्षे भिक्षावहे भिक्षामहे। लिटि बिभिक्षे बिभिक्षाते बिभिक्षिरे, बिभिक्षिषे बिभिक्षाथे बिभिक्षिध्वे, बिभिक्षे बिभिक्षिवहे बिभिक्षिमहे। लुटि भिक्षिता भिक्षितारौ भिक्षितारः, भिक्षितासे भिक्षितासाथे भिक्षिताध्वे, भिक्षिताहे भिक्षितास्वहे भिक्षितास्महे। लिटि भिक्षिष्यते भिक्षिष्येते भिक्षिष्यन्ते, भिक्षिष्यसे भिक्षिष्येथे भिक्षिष्यध्वे, भिक्षिष्ये भिक्षिष्यावहे भिक्षिष्यामहे। लोटि भिक्षतां भिक्षेतां भिक्षन्तां, भिक्षस्व भिक्षेथां भिक्षध्वं, भिक्षै भिक्षावहै भिक्षामहै। लङि अभिक्षत अभिक्षेताम् अभिक्षन्त, अभिक्षथा अभिक्षेथाम् अभिक्षध्वम्, अभिक्षे अभिक्षावै अभिक्षामहि। विधिलिंगि भिक्षेत भिक्षेयाताम् भिक्षेरन्, भिक्षेथा भिक्षेयाताम् भिक्षेध्वम्, भिक्षेय भिक्षेवै भिक्षेमहि। आशीर्लिंगि भिक्षिशिष्ट भिक्षिषीयास्तां भिक्षिषीरन्, भिक्षिशिष्ठा भिक्षिषीयास्थां भिक्षिषीध्वम्, भिक्षिषीय भिक्षिषीवहि भिक्षिषीमहि। लुङि अभिक्षिष्ट अभिक्षिषाताम् अभिक्षिषत, अभिक्षिष्ठा अभिक्षिषाताम् अभिक्षिध्वम्, अभिक्षिषि अभिक्षिष्वहि अभिक्षिष्महि। लृङि अभिक्षिष्यत अभिक्षिष्येताम् अभिक्षिष्यन्त, अभिक्षिष्यथा अभिक्षिष्येताम् अभिक्षिष्यध्वम्, अभिक्षिष्ये अभिक्षिष्यावहि अभिक्षिष्यामहि। एवं भिक्ष धातोः रूपाणि उक्तानि। अग्रे धातुरस्ति क्लेश अव्यक्तायां वाचि। अस्फुट वचने अयं धातुः अस्ति। लोके तु क्लेश शब्दः दुःखे अर्थे प्रसिद्धः। क्लेशः दुःखं कष्टम्। अस्य धातोः रूपाणि लटि क्लेशते, लिटि चिक्लेशे, लुटि क्लेशिता, लिटि क्लेशिष्यते, लोटि क्लेशतां, लङि अक्लेशत, विधिलिंगि क्लेशेत, आशीर्लिंगि क्लेशिशिष्ट, लुङि अक्लेशिष्ट, लिङि अक्लेशिष्यत। बाधने इति दुर्गा दुर्गाचार्यः अस्य धातोः रूपं बाधनम् इच्छति। क्लेशते लटि रूपम् उक्तं, चिक्लेशे लिटि रूपम् उक्तम्। अग्रे धातुरस्ति दक्ष वृद्धौ शीघ्रार्थे च। दक्ष नगर्यां वसामः वयम्। इयं दक्ष नगरी वर्तते, राज्ञो दक्षस्य नगरी। अतः दक्षेश्वरः महादेवः अत्र विराजते श्वशुरालये। अयं दक्ष धातुः वृद्धौ अर्थे अपि वर्तते, शीघ्रार्थे च वर्तते। लोके दक्ष शब्दः कुशले अर्थे प्रसिद्धः।
दक्ष कुशल क्रिया दक्षो दक्षः क्रतुपतिरधीशः महिम्नः स्तोत्रे स्मर्यते श्लोकः न स्मर्यते क्रिया दक्षो दक्षः क्रतुपतिरधीशस्तनुभृताम् ऋषीणाम् आर्त्विज्यम् शरण शरणद सदस्याः सुरगणा क्रतुभ्रंशस्त्वत्तः क्रतुफलविधानव्यसनिनो ध्रुवं कर्तुः श्रद्धा विरहितो ध्रुवं कर्तुः श्रद्धा विरहित मखः अविचारः भवति एवं वर्तते कर्तुः श्रद्धा विरहितो यत्किमपि अस्ति अर्थः अस्ति श्रद्धा विरहितः यः यज्ञः सः अविचार एव भवति अतएव श्रद्धायाः अभावात् यः भवान् क्रतोः फलस्य व्यसनी वर्तते क्रतुफल विधान व्यसनी वर्तते फलदाता वर्तते तेनैव भवता क्रतोः विध्वंसः कृतः कुतः कस्मात् कारणात् क्रतोः विध्वंसः कृतः तत्र श्रद्धायाः अभावात् दक्ष धातोः रूपाणि लटि दक्षते लिटि ददक्षे लुटि दक्षिता लिटि दक्षिष्यते लोटि दक्षताम् लङि अदक्षत विधिलिंगि दक्षेत आशीर्लिंगि दक्षिशिष्ट लुङि अदक्षिष्ट लृङि अदक्षिष्यत अग्रे दीक्ष मौण्ड्येज्योपनयन नियम व्रतादेशेषु दीक्ष धातोः अर्थाः वर्णिताः के अर्थाः सन्ति मौण्ड्यम मुण्डनम क्षौरकर्म शिरसः केशानां वपनम मौण्ड्यम तस्मिन् अर्थे मौण्ड्यम केशानां वपनम इज्या यज्ञः इज्याध्ययन दानानि इज्या अर्थात यज्ञः यज धातोः एव रूपं भवति इज्या उपनयनम जानन्ति एव सर्वे गुरूणां समीपे विद्याध्ययनार्थं प्रापणं नियमः व्रतः आदेशश्च एतेषु अर्थेषु अयं धातुः वर्तते दीक्ष धातु दीक्षा लोके प्रसिद्धा शिक्षा दीक्षा गुरोः मंत्रग्रहणं दीक्षा भवति दीक्ष धातोः रूपाणि लटि दीक्षते लिटि दिदीक्षे लुटि दीक्षिता लृटि दीक्षिष्यते लोटि दीक्षताम् लङि अदीक्षत विधिलिंगि दीक्षेत आशीर्लिंगि दीक्षिशिष्ट लुङि अदीक्षिष्ट लृङि अदीक्षिष्यत अग्रे वर्तते ईक्ष दर्शने दर्शने अर्थे ईक्ष धातुः अस्ति अस्मिन् धातौ तेषां उपसर्गाणां प्रयोगेण बहवः अर्थाः भवन्ति ईक्षते पश्यति निर इति उपसर्ग पूर्वक प्रयोगे निरीक्षते निरीक्षणं करोति एकं दर्शनं भवति सामान्य दर्शनम् अपरं भवति निरीक्षणं विशेष दर्शनं कः किं करोति इति युक्तं करोति वा अयुक्तं करोति वा इति निरीक्षणं भवति परीक्षासु निरीक्षकाः भवन्ति ते निरीक्षन्ते कश्चन छात्रः कामपि
अवैध गति गतिम न कुर्यात्, नियम विरुद्धम किमपि न कुर्यात्। परिपूर्वकस्य इक्ष धातु हो परीक्षा परीक्षते परीक्षां गृह्णाति, भवन्तः परीक्षां लिखन्ति, परीक्षा गृह्यन्ते गुरुभिः। संपूर्वकस्य समीक्षा समीक्षणम्, एवमेव अपपूर्वकस्य अपेक्षा उपपूर्वकस्य उपेक्षा अधिपूर्वकस्य अधीक्षणम्, प्रतिपूर्वकस्य प्रतीक्षा प्रतीक्षण बहवः अर्थाः भवन्ति। तेषां तेषाम् उपसर्गाणां योगे ते ते अर्थाः भवन्ति। बहुवर्थकः अयं धातुः, बहुप्रयोग विषयः। धातोः रूपाणि लटि ईक्षते, लिटि इजादि गुरुमत्वात् आमि ईक्षां चक्रे ईक्षां बभूव ईक्षामास, लुटि ईक्षिता लिटि ईक्षिष्यते लोटि ईक्षतां लङि ऐक्षत विधिलिंगि ईक्षेत आशीर्लिंगि ईक्षिशिष्ट लुङि ऐक्षिष्ट लिंगि ऐक्षिष्यत। अग्रे अस्ति ईश गति हिंसा दर्शनेषु, गतौ अर्थे हिंसायाम् अर्थे दर्शने च अर्थे अयं धातुरस्ति ईश धातुः। लटि ईशते लिटि ईशान चक्रे ईशां बभूव ईशामास, लुटि ईशिता लिटि ईशिष्यते लोटि ईशतां लङि ऐशत विधिलिंगि ईशेत आशीर्लिंगि ईशिशिष्ट लुङि ऐशिष्ट लिंगि ऐशिष्यत। मनीषा इत्यत्र अयमेव धातुः, मनसः ईशा मनीषा बुद्धिः। ईश धातोः गुरोश्च हल इति अप्रत्ययेटापि ईशा इति रूपं भवति। तस्य मनःशब्देन सह समासे मनसः ईशा मनीषा, मनस् इत्यस्य अस् इति शब्दस्य ईशा इत्यस्य इकारस्य उभयोः स्थाने पररूपं भवति। केन? शकन्ध्वादिषु पररूपं वाच्यं, शकन्ध्वादिगणे पाठात्। मनीषा। अग्रे भाष व्यक्तायां वाचि, स्पष्टवाण्याम् अयं धातुः अस्ति भाषते, सुप्रसिद्धः बहुप्रयुज्यते अयं धातुः। अस्मादेव धातोः भाषा शब्दः, भाषा भाषा निबद्धमति मंजुलमातनोति। रामायणे रामचरितमानसे भक्त कवि तत्र भगवान् तुलसीदासः लिखति भाषा निबद्धम, तत्र भाषा शब्दस्य प्रयोगः देश भाषायां, अवधि भाषायां, ब्रज भाषायां, देशज भाषायां कृतः अस्ति। पाणिनिना संस्कृतस्य कृते भाषा शब्दस्य प्रयोगः कृतः। छन्दसः कृते छन्दस् शब्दस्य, वेद शब्दस्य, निगम शब्दस्य, श्रुति शब्दस्य प्रयोगः अस्ति। लौकिक भाषायाः कृते भाषा शब्दस्य प्रयोगः अस्ति। सूत्रे स्थाने स्थाने प्रयुज्यते भाषायाम्। विभाषा विपूर्वकस्य विभाषा इति प्रयोगः, सर्वत्र विभाषा गोः, उपभाषा भाषणं, व्याख्यातारः भाषणं प्रयच्छन्ति प्रददति, भाषन्ते विद्वांसो भाषन्ते। प्रचुर प्रयोग विषयः अयं धातुः। अतः अस्य धातोः सर्वाणि रूपाणि वक्तव्यानि। लटि
भाषते भाषेते भाषन्ते भाषसे भाषेते भाषद्वे भाषे भाषावहे भाषामहे। गुरुचरणैः त्रिपथगायां या भगवत्याः सरस्वत्याः स्तुतिर्लिखिता तत्र भाषा शब्दस्य प्रयोगः अस्ति। ब्रह्मविदां सरसामृत भाषे ब्रह्मसुते श्रुति भारती वंदे। भाषा शब्दस्य संबोधने भाषे वर्तते। लटी रूपाणि उक्तानि। लिटि बभाषे बभाषाते बभाषिरे बभाषिषे बभाषाथे बभाषिद्वे बभाषे बभाषिवहे बभाषिमहे। लुटि भाषिता भाषितारौ भाषितारः भाषितासे भाषितासाथे भाषिताद्वे भाषिताहे भाषितास्महे भाषितास्महे। लिटि भाषिष्यते भाषिष्येते भाषिष्यन्ते भाषिष्यसे भाषिष्येते भाषिष्यद्वे भाषिष्ये भाषिष्यावहे भाषिष्यामहे। लोटि भाषतां भाषेतां भाषन्तां भाषस्व भाषेतां भाषध्वं भाषै भाषावहै भाषामहे। लङि अभाषत अभाषेताम अभाषन्त अभाषथा अभाषेताम अभाषध्वम अभाषे अभाषावहि अभाषामहि। विधिलिंगी भाषेत भाषेयाताम भाषेरन् भाषेथा भाषेयाताम भाषेध्वम भाषेय भाषेवहि भाषेमहि। आशीर्लिंगी भाषिशिष्ट भाषिषीयास्तां भाषिषीरन् भाषिशिष्ठा भाषिषीयास्तां भाषिषीध्वं भाषिषीय भाषिषीवहि भाषिषीमहि। लुङि अभाषिष्ट अभाषिषाताम् अभाषिषत अभाषिष्ठा अभाषिषाताम् अभाषिध्वम अभाषिषि अभाषिष्वहि अभाषिष्महि। लृङि अभाषिष्यत अभाषिष्येताम् अभाषिष्यन्त अभाषिष्यथा अभाषिष्येताम् अभाषिष्यध्वम अभाषिष्ये अभाषिष्यावहि अभाषिष्यामहि। अग्रे वर्ष स्नेहने स्नेहने अर्थे वर्ष धातु वर्तते। अस्य रूपाणि लटि वर्षते लिटि ववर्षे लुटि वर्षिता लिटि वर्षिष्यते लोटि वर्षतां लङि अवर्षत विधिलिंगी वर्षेत आशीर्लिंगी वर्षिशिष्ट लुङि अवर्षिष्ट लिंगी अवर्षिष्यत। दन्त्योष्ठादि वकारादि बकारादि नास्ति पवर्ग तृतीय आदि नास्ति अपितु दन्त्योष्ठः या वकारः तदादि अस्ति। बवर्षे इति लिटि रूपम् उक्तम्। गेश्री अन्विच्छायाम् अन्विच्छा अर्थात अन्वेषणम् अग्रे लिखितम् अस्ति अन्वेषणं मार्गणं तत्र वर्तते अयं धातुः अयं ऋदित वर्तते तस्य फलं नागलोपि शाश्वतताम्। गेश धातोः रूपाणि लटि गेशते लिटि जिगेशे लुटि गेशिता लिटि गेशिष्यते लोटि गेशतां लङि अगेशत विधिलिंगी गेशेत आशीर्लिंगी गेशिशिष्ट लुङि अगेशिष्ट लृङि अगेशिष्यत। गलरेसि इत्येके केषाञ्चित् मते गलरेश्री धातुः वर्तते तस्य रूपाणि लटि ग्लेशते लिटि जिग्लेशे
लुटी ग्लेशिता लृटी ग्लेशिष्यते लोटी ग्लेशताम लंगी अग्लेशत विधिलिंगी ग्लेशित आशीर्लिंगी ग्लेशिशिष्ट लुंगी अग्लेशिष्ट लिंगी अग्लेशिष्यत। अग्रे क्वचित् ग्रंथे पेश्री वर्तते अत्र ग्रंथे ये श्री अस्ति ये श्री प्रयत्ने ग्रंथांतरे पेश्री प्रयत्ने इति पाठभेदो वर्तते। भवतु यदि ये श्री धातुः अस्ति तर्हि रूपाणि येषते लटि येषे लिटि लुटि येषिता लिटि येषिष्यते लोटि येषताम लंगि अयेषत विधिलिंगि येषेत आशीर्लिंगि येषिशिष्ट लुंगि अयेशिष्ट लृंगि अयेशिष्यत। यदि पेश्री वर्तते तर्हि लटि पेशते लिटि पिपेशे लुटि पेशिता लृटि पेशिष्यते लोटि पेशताम लंगि अपेशत विधिलिंगि पेशेत आशीर्लिंगि पेशिशिष्ट लुंगि अपेशिष्ट लृंगि अपेशिष्यत। अग्रे जेश्री णेश्री एश्री प्रेश्री गतौ चत्वारः धातवः सन्ति गत्यर्थकाः। तत्र जेष धातोः रूपाणि लटि जेषते लिटि जिजेषे लुटि जेषिता लृटि जेषिष्यते लोटि जेषताम लंगि अजेषत विधिलिंगि जेषेत आशीर्लिंगि जेषिशिष्ट लुंगि अजेशिष्ट लृंगि अजेशिष्यत। णेश धातु णोपदेशः अस्ति णोनः इति णकारस्य नकारो भवति। रूपाणि लटि नेशते लिटि निनेशे लुटि नेशिता लृटि नेशिष्यते लोटि नेशताम लंगि अनेशत विधिलिंगि नेशेत आशीर्लिंगि नेशिशिष्ट लुंगि अनेशिष्ट लृंगि अनेशिष्यत। एष धातोः लटि एषते लिटि एषाञ्चक्रे इत्यादि गुरुमान अस्ति अतः आम प्रत्ययो भवति। लुटि एषिता लृटि एषिष्यते लोटि एषताम लंगि ऐषत विधिलिंगि एषेत आशीर्लिंगि एषिशिष्ट लुंगि ऐशिष्ट लृंगि ऐशिष्यत। अग्रे अस्ति प्रेष धातुः लटि प्रेषते प्रेषणं प्रसिद्धम् लटि प्रेषते लिटि पिप्रेषे लुटि प्रेषिता लिटि प्रेषिष्यते लोटि प्रेषताम लंगि अप्रेषत विधिलिंगि प्रेषेत आशीर्लिंगि प्रेषिशिष्ट लुंगि अप्रेषिष्ट लृंगि अप्रेषिष्यत। एवं भाति यत् अत्र प्र इति उपसर्गः स्यात् किन्तु तथा नास्ति अत्र प्र इति उपसर्गो नास्ति प्रेष इति धातु रूपं वर्तते शुद्धम् अतएव लंगि अप्रेषत। जेषते नेषते एषाञ्चक्रे एष धातुः लिटि पिप्रेषे लिटि रेश्री हेश्री ह्रेश्री अव्यक्ते शब्दे अस्फुटध्वनौ एते त्रयः धातवः सन्ति। तत्र आद्यो वृक शब्दे रेष रेषणं वृकस्य शब्दः ततो द्वौ अश्व शब्दे हेषणं हरेषणं अश्व शब्दः अश्वं यथा शब्दाययति तदुच्यते हेषणं वा रेषणं वा। अश्वाः हेषन्ते रेषन्ते वृकाः वृकाः रेषन्ते। रेष धातोः रूपाणि लटि रेषते लिटि रिरेषे लुटि रेषिता लृटि रेषिष्यते लोटि रेषताम लंगि अरेषत विधिलिंगि रेषेत आशीर्लिंगि रेषिशिष्ट लुंगि अरेशिष्ट लृंगि अरेशिष्यत। हेष धातुः लटि हेषते लिटि जेषे लुटि हेषिता लृटि हेषिष्यते लोटि हेषताम लंगि अहेषत विधिलिंगि हेषेत आशीर्लिंगि हेषिशिष्ट लुंगि अहेशिष्ट लृंगि अहेशिष्यत। ह्रेष धातुः लटि ह्रेषते लिटि जिह्रेषे लुटि ह्रेषिता लृटि ह्रेषिष्यते
लोटी हरेशताम लंगी अहरेशता विधिलिंगी हरेशेत आशीर्लिंगी हरेशी शिष्ट लुंगी अहरे शिष्ट लिंगी अहरे शिष्यत हरेशते हेशते हरेशते एकैकं लटी रूपम उक्तम भवतु अत्रैव भवतु पाठविरामः ओम शांति शांति शांति।